पंचमः सर्गः भवनविचयः। ततः समध्यं गतमं सुमन्तं ज्योत्स्नावितानं महदुद्वमन्तं ततश्च धीमान् द्विभानुमन्तं गोष्ठवृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ततश्च शीतांशुमथाभियान्तं या भाति लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था राजसा चारुनिकाशरस्था हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलः श्वेत इवोच्छृशृङ्गः अस्तीव चाम्बूनदबद्धशृङ्गो रराजचन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्को महाग्रहाग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रस्तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदयनष्टदोषः प्रवृद्धरक्षः पिशिताशदोषः रामाभिरामेर्चित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीस्वनाः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमातानि समाकुलानि रताश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् च कपिः कुलानि परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति तदर्श कान्ताश्च समालपन्त्यस्तथा परास्तत्र पुनः स्वपन्त्यः स्वरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा ससद्भिः राजवीरैश्च विनिश्वसद्भिः ह्रदो भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिदाभिधानान् संशद्दधानान् जगतः प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुर्यातुधानान् ननन्ददृष्ट्वा च स तान् स्वरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स तदानुरूपान् ददर्शकांश्चिच्च पुनर्विरूपान् ततो वहार्हाः सुविशुद्धभावास्तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्शतारा इव सुप्रभावाः श्रिया ज्वलन्तीस्त्रपयोपगूढा निशीथकाले रमणोपगूढाः तदर्शकाश्चित् प्रमदोपगूढा यथा विहङ्गा कुसुमोपगूढाः अन्याः पुनर्हर्म्यतलोपविष्टास्तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः प्रिया धर्मपरा निविष्टा ददर्श धीमान् मदनाभिविष्टाः अप्रावृताः काञ्चनराजिवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्च शलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतयुक्ताः प्रसमीक्ष्य रामाः गृहेषु रुष्टाः परमाभिरामा हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमाला वक्त्राक्षिपाक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतह्रदानामिव चारुमालाः नत्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्मे मनसाभिजातां सनातने वर्त्मनि सन्निविष्टां रामे क्षणां तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यो वराभ्यश्च सदा विशिष्टाम् ऊर्ष्णार्दितां सानुसृतास्रकण्ठीं पुरा वरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं मने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्ररेखां पां सुप्रदिग्धामिव हेमरेखां क्षतप्ररूढामिव बाणरेखां वायुप्रबिन्नामिव मेघरेखां सीतामपश्यन् मनुजेश्वरस्य रामस्य पत्नीं मदतां वरस्य बभूव दुःखाभिहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे भुवनविचयो नाम पञ्चमः सर्गः।
जानकीकान्तस्मरणं जय जय राम राम।